अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्तमुत्तापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु। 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 अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्तमुत्तापितपद्मयोनिः अनन्तभूमाममरोगराशिं
निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः
अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः
त्वमित्तमुत्तापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे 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 त्वमित्तमुत्तापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णो
अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु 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 अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं
निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः
अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमाममरोगराशिं निरुन्दिवातालयवासविष्णु।